अभवत् महोदय। अभवत् महोदय। अभवत् अस्तु। महोदय। सर्वेषाम् अभवत् वा? आम् सर्वेषाम् महोदय। अस्तु भवतु। तो एवं प्रकारेण आम् वयं दृष्टवन्तः किं मे अतीतकालस्य कृते यदि पुरुषाः भवन्ति तर्हि वान् इति लेखनीयं भवति। तत्र प्रत्ययस्य प्रयोगः जातः। अनन्तरं वयं यदा इतोपि पठिष्यामः व्याकरणं पठिष्यामः तदा प्रत्ययविषये अपि भवन्तः ज्ञातुं शक्नुवन्ति। अधुना केवलं चिन्तयन्तु सरलसम्भाषणमस्ति। अतः कक्षायां केवलं यदि पुरुषः भवति वान् इति योजयतु, यदि महिला भवति तर्हि वति इति योजयतु। अस्तु। इदानीम् एकमेकम् उदाहरणं दातुं शक्नोति वा? एकमेकम् उदाहरणं ददाति वा? कः कः ददाति? का ददाति? अस्तु। हा, तो रश्मि वदतु, एकम् उदाहरणं ददातु। नमो नमः गुरुमा। नमो नमः। रामः हसितवान्। रामः हसितवान्। बहु शोभनम्। अर्पिता वदतु। बालकः आगतवान्। हा, ऋतुमयि। तृप्तिमयी। सन्ध्याराणी। छात्रः पठितवान्। छात्रः पठितवान्। सन्ध्याराणी। रामः मन्दिरं गतवान्। आम्। रश्मिरेखा। रमेशः गतवान्। सुन्दरम्। ज्योतिर्मयी। विद्यालयं गतवती। हाँ, गतवती नहीं, अभी केवलम वाम लगाओ, पुल्लिंग में लगाओ। ठीक है, अभी केवल पुल्लिंग में होना है। हम्म वदतु ज्योतिर्मयी। बालकः विद्यालयं गतवान्। आम्, सुन्दरम्। सागरिका वदतु। आं महोदय। श्यामः विद्यालयं गतवान्। आम्, सुन्दरम्। सागरिका वदतु। आं महोदय। श्यामः विद्यालयं गतवान्। अंकिता। बालकः विद्यालयं गतवान्। विद्यालय को मत छोड़ो, विद्यालय। ठीक है, विद्या करना है ना। सुष्मिता। आम् महोदय। रामः आगतवान्। हम्म, सुमित्रा। बालकः विद्यालयं गतवान्। संगीता। संगीता। रामः काव्यं लिखितवान्। हम्म, हरप्रिया। बालकः पठितवान्। शुभलक्ष्मी। रामः खादितवान्। दीपू। विवेकः उद्यानं गतवान्। सुन्दरम्। रश्मिता। रामः मन्दिरं गतवान्। उत्तमम्। ललिता। रामः देवालयं गतवान्। सुन्दरम्। वनिता। रामः पुष्करिणीं गतवान्। सुन्दरम्। दीपाञ्जलि। नमो नमः गुरुमा। नमो नमः। सीताः गृहं गतवान्। सीता न भवति, सीता तु स्त्रीलिङ्गे अस्ति। पुल्लिङ्गे रामः वदतु। गृहं गतवान्। आम्, रामः गृहं गतवान्। रेखा। नमो नमः गुरुमा। नमो नमः। मोहनः पुस्तकं लिखितवान्। तुलसी। आं महोदय। नमो नमः। नमो ज्येष्ठपिता नमः। जलं पीतवान्। आम्, सुन्दरम्। इप्सिता। राकेशः हसितवान्। सुन्दरम्। इति। बालकः आगतवान्।
हाँ, अनिमा। श्यामः गतवान् धर्मेजय। आं महोदय ब्राह्मणः पूजितवान्। सुंदर। रंजिता। गोविन्दः गृहं गतवान्। ममता। बालकः खादितवान्। अनन्या। बालकः लिखितवान्। सुनी। छात्रः पठित राजलक्ष्मी। बालकः हसितवान्। शुभलक्ष्मी। गृहं आगतवान्। विजया लक्ष्मी। लक्ष्मण विद्यालय गतवान्। विद्यालयं। विद्यालयं गतवान्। पुनः वदतु। लक्ष्मण विद्यालयं गतवान्। विद्यालयं। सुरेश। आं गुरुमा नमो नमः। नमो नमः। रामो आगतवान्। लोपामुद्रा। बालकः पीबतवान्। पीतवान्। पीतवान् वदतु। बालकः पुनः। पीतवान्। आम्, सुन्दरम्। अच्छा, पुष्पा। आं महोदय। हम्म, छात्रः पठितवान्। सुन्दरं, धन्यवादः। तो एवं प्रकारेण वयमत्र पठितवन्तः वां द्वारा। अधुना वति द्वारा किञ्चित् अभ्यासं कुर्मः, अग्रे सरामः। गच्छति गतवती, आगच्छति आगतवती, पठति पठितवती, लिखति लिखितवती, खादति खादितवती, पिबति पीतवती, हसति हसितवती। पठन्तु, एकवारं पठन्तु। गच्छति गच्छति गतवती गतवती आगतवती पठति लिखितवती खादितवती पिबति खादति खादितवती पिबति हसति हसितवती। सुन्दरं। तो अधुना वाक्यरचनां कुर्मः। यथा महिला गतवती, महिला आगतवती, महिला पठितवती, महिला लिखितवती, महिला खादितवती, महिला पीतवती, महिला हसितवती। राधिका, राधिका द्वारा वाक्यरचनां कुर्वन्तु। राधिका गतवती राधिका पठितवती। राधिका पठति राधिका पठितवती। राधिका हसितवती। राधिका हसितवती। माता। माता माता गतवती। सुन्दरं। पुनश्च अंबिका, अंबिका। अंबिका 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 उपविष्टवती। दीपक वदतु। हाँ, दीपक वदतु। महिला, महिला। दीपक वदतु महिला। महिला क्रीडितवती, महिला दृष्टवती, महिला उक्तवती, महिला धावितवती, महिला कृतवती, महिला उत्थितवती, महिला उपविष्टवती। सुन्दरं। पुष्पा, पुष्पा। आं महोदय। आम्, भवती भवत्याः नाम्ना एव वदतु। पुष्पा क्रीडितवती, पुष्पा दृष्टवती, एवं वदतु।
बोलो। म्यूट है आपका बेटा। मैम आओ थरे। हाँ, क्या कुछ नहीं दिख रहा है क्या? हम्म। मैम मैम स्त्रीलिंग लगे किसी कोई भी? हाँ, स्त्रीलिंग। सीता अभी क्रीडितवती। हाँ, नहीं नहीं, एक काम करो। पुष्पा पुष्पा क्रीडितवती पुष्पा दृष्टवती वदतु। आम महोदय। पुष्पा क्रीडितवती पुष्पा दुष्टवती पुष्पा उक्तवती पुष्पा उदितवती पुष्पा कुटवती पुष्पा उ- उत्तवती पुष्पा उपदिष्टवती एक काम करो, उपविष्टवती। हाँ, मैंने इसलिए आपको पूछा है। यहाँ उदितवती तो नहीं है, उक्तवती। बोलो, उक्तवती। पुष्पा पुष्पा, उक्तवती हाँ, उक्तवती। ठीक है, पुष्पा बोलनी उक्तवती। थी। आम महोदय। इसने कहा मतलब पहले कार्य हो चुका है, बोलने का कार्य हो चुका है। यहाँ धावितवती, पुष्पा धावितवती वदतु। पुष्पा धावितवती सुंदरम। पुष्पा क्रीतवती। पुष्पा कृतवती अत्र पुष्पा उत्थितवती। पुष्पा उदितवती उत्थि, उत्थि। बोलो, पुष्पा उत। उत देखो यहाँ पर दो अक्षर है ना बेटा, उत। एक बार उत, उसके बाद थीतवती, उत्थितवती। बोलो। पुष्पा उत्थितवती हाँ, और दो तीन बार बोलो, उच्चारण करो, ठीक हो जाएगा। उत्थितवती। पुष्पा उत्थितवती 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 उत्थितवती। जो आप लोगों को समस्या होती है ना उच्चारण करने में, उस शब्द को कम से कम 5 बार बोला करो एक साथ। ठीक है, अस्तु। पुष्पा उपविष्टवती, उपविष्टवती वदतु। पुष्पा उपविष्टवती उपविष्टवती। अस्तु, शोभनं, धन्यवादः। तो एवं प्रकारेण वयं स्त्रीलिङ्गे अपि पठितवन्तः। अतीतकालः कः विषयः? अतीतकालः। काल अतीतकालः अतीतकालः इति वयं पठितवन्तः। अस्तु, इदानीम् अत्र पश्यन्तु। ह्यः पठितवान्, ह्यः इत्युक्ते गतदिवसे। तो गतदिवसे इति अभवत् चेत् अतीतकालः अभवत् न। गतदिवसे पार हो चुका है। पिछले कल तो अतीत काल हो चुका है, इसलिए पठितवान्। बालकः ह्यः पठितवान्, दीपकः ह्यः पठितवान्, सुरेशः ह्यः पठितवान्। एवं प्रकारेण वयं वाक्यरचनां कर्तुं शक्नुमः। अधुना अत्रापि यथा माला ह्यः पठितवती, गीता ह्यः पठितवती, रमा ह्यः पठितवती। इस तरह से हम लोगों ने पढ़ा। तो एवं प्रकारेण यहाँ पर देखो, अहम जब होगा, अभी तक हम लोगों ने बालक या कुछ और जो हम लोगों ने नाम लिया है, किसी और का नाम लिया है। अभी हम अपने लिए बोलना चाहेंगे तो फिर क्या होगा? मैंने पढ़ा था या मैंने पढ़ी थी। ठीक है, तो इसके लिए हम लोग क्या करेंगे? अहम गतवान, गतवान या पठितवान, पढ़ने का बात है ना, तो इसलिए पठितवान। अहम पठितवान। पुल्लिंगे, स्त्रीलिंगे अहम पठितवती। जैसे कि जो पुरुष है वह वान लगाएंगे और जो महिला है वो
वती लगाएंगे। मैंने पढ़ा, मैं गया था, मैं गया था, तो गया था क्या होगा पुल्लिंग में? गतवान। अहम गतवान। और मैं गई थी, स्त्रीलिंग है किम भवति? गतवती अहम गतवती। गतवती गतवती, मैं अहम गतवती गई थी। अस्तु। मैं आया था, अहम आगतवान, मैं आई थी, अहम आगतवती। अहम पठितवान पठितवती, अहम लिखितवान लिखितवती, अहम खादितवान खादितवती, अहम पीतवान पीतवती। एवं प्रकारेण एकवारं पठन्तु। ମୁଁ ପଢୁଥିଲି किं भवति? पठितवान् पठितवती। अस्तु भवतु तर्हि। तो एवं प्रकारेण इतोपि वाक्यानि सन्ति, भवन्तः सम्यक्तया पठन्तु, अवगच्छन्तु, वाक्यरचनां स्वयमपि लिखन्तु। ये सब जितने सारे वाक्य है ना, आप सब खातिका में लिख कर रखना। और जब लिखोगे ना, उसमें लिखते समय क्या करोगे? बोल बोल कर लिखना, तब जाकर और भी अच्छे से स्मरण में रह जाएगा। ठीक है? अस्तु। अधुना अधुना अपरः विषयः अस्ति अपि। अपि पश्यति वा? अपि एषः विषयः लिखित्वा स्थापयन्तु। अपि अपि, ये मैं घुमा रही हूँ ना अपि के ऊपर, तो ये वाला विषय है, अभी पढ़ेंगे हम लोग। अपि लिखन्तु, खातिकायां लिखन्तु। अपि। हाँ, तो अधुना पश्यन्तु। अहं केवलं वदामि, भवन्तः केवलं शृण्वन्तु। हाँ, नौका समुद्रे तरति, नौका जले तरति, नौका तडागे तरति, नौका नद्याम् अपि तरति। नौका कुत्र कुत्र तरति, मतलब नाव कहाँ कहाँ तैरता है। नौका समुद्रे तरति, नाव समुद्र में तैरता है। नौका जले तरति, नाव पानी में तैरता है। नौका तडागे तरति, नाव तडाग में तैरता है। नौका नद्याम अपि तरति, नाव नदी में भी तैरता है। नदी में भी तैरता है। तो भी जो लग रहा है ना, उसको संस्कृत में अपि बोला जाता है। ठीक है? अपि। अच्छा, अत्र पश्यन्तु। बालकः किं किं जानाति? बालकः श्लोकं जानाति, बालकः मन्त्रं जानाति, बालकः कथाम् अपि जानाति। तो बालक श्लोक को जानता है, बालक मंत्र को जानता है, बालक कथा को भी जानता है। ठीक है? तो एवं प्रकारेण अधुना एषः विषयः यः वर्तते, तं विषयं वयं लिखामः।
यथा यथा अस्ति अत्र पश्यन्तु नौका प्रथमः अपि इति विषयः विषयस्य नाम किमस्ति अपि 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 वाक्यरचना यथा नौका नौका समुद्रे तरति समुद्रे तरति नौका जले तरति नौका तडागे तरति नौका नद्याम् अपि अपि तरति पठन्तु एतत् पठन्तु नौका नौका समुद्रे तरति नौका जले तरति नौका तडागे तरति नद्याम् अपि तरति सुन्दरम् पुनश्च अत्र अपरः अस्ति किं बालकः श्लोकं मन्त्रं कथाम् अपि जानाति अस्तु बालकः मन्त्रं जानाति बालकः किमस्ति श्लोकं जानाति श्लोकं जानाति बालकः कथाम् अपि जानाति पठन्तु बालकः मन्त्रं जानाति बालकः श्लोकं जानाति बालकः कथाम् अपि जानाति एतत् लिखित्वा स्थापयन्तु इदानीं लिखित्वा स्थापयन्तु वाक्यरचना अवसरे समस्या न भवति शीघ्रं लिखित्वा स्थापयन्तु अभवत् महोदय अस्तु इदानीम् अत्र पश्यन्तु इतोपि सन्ति बालिका किं किं जानाति वदन्तु इदानीं बालिका गीतं जानाति बालिका वाहनचालनं जानाति बालिका नृत्यमपि जानाति नित्यम अपि जानाति अंतिम में जो काम होगा उससे पहले अपि लगा देना है नित्यम अपि जानाति अस्तु मित्रं किं किं जानाति वदन्तु मित्रं संस्कृतं जानाति मित्रं हिन्दी मित्रं
हिंदी अपि जानाति। हिंदीम द्वितीय विभक्ति लगाओ। हिंदीम अपि जानाति। वदन्तु। हिंदीम मित्रं हिंदीम् अपि जानाति। अत्र वने किं किम् अस्ति? वदन्तु। वने गजः अस्ति। वने सिंहः अस्ति, वने सिंहः वने बानरः अस्ति, वने सिंहः अस्ति, वने बानरः वनं अस्ति, बानरम् अपि अस्ति। अस्ति। वने गजः अस्ति, वने सिंहः अस्ति, वने वानरः अस्ति, वने सर्पः अपि अस्ति। अस्तु। स्यूते किं किम् अस्ति? वदन्तु। स्यूते लेखनी अस्ति। स्यूते पत्रिका अस्ति। स्यूते मालिका अस्ति। स्यूते लेखम् अपि अस्ति। स्यूते पापिका अपि अस्ति। सुन्दरम्। अच्छा, गृहे किं किम् अस्ति? वदन्तु। गृहे भोजनम् अस्ति, दूरदर्शनम् अस्ति, गृहे पीठम् अस्ति, दूरदर्शनम् अपि अस्ति। सुन्दरम्। मार्गे किं किम् अस्ति? वदन्तु। मार्गे मार्गे बालः अस्ति, छात्रिकाः अस्ति, मार्गे मन्दिरम् अस्ति, मार्गे वाहनम् अपि अस्ति। वृक्षे किं किम् अस्ति? वृक्षे फलम् अस्ति, फलम् अस्ति, वृक्षोन्नम् अस्ति, वाटिकायां किं किम् अस्ति? वाटिकायां लता अस्ति, तडागः अस्ति, वाटिकायां फलम् अस्ति, वाटिकायां जनाः अपि अस्ति। जनाः, यहाँ पर जनाः है ना, तो जनाः बहुवचन में है। ठीक है, तो जनाः अस्ति का बहुवचन क्या होगा? सन्ति। सन्ति बोल देना है। ठीक है, अस्तु। कोशे किं किम् अस्ति? वदन्तु। कोशः पत्रम् अस्ति, कोशे पत्रम् अस्ति, कोशे लेखनी अस्ति, कोशे धनम् अस्ति। कोशे हाँ, किसी ने मैंने हटाया है। किसी ने कोशः ऐसे बोल दिया। कोशः पत्रम् अस्ति, ऐसा नहीं होगा। कोशे सप्तमी करना पड़ेगा। कोश में, ठीक है। कोशे पत्रम् अस्ति, कोशे धनम् अस्ति, कोशे चित्रम् अस्ति, कोशे लेखनी अपि अस्ति। स्पष्टमस्ति वा? आम् महोदय। अस्तु, भवतु नाम तर्हि स्पष्टमस्ति चेत्। अधुना पश्यन्तु, संख्या विशेषणानि लिंगभेदः। मैंने उस दिन बोला था 1 से 4 तक लिंग भेद होता है। पुल्लिंग का अलग रूप, स्त्रीलिंग का अलग रूप और नपुंसक का अलग रूप होता है। तो एकः बालकः, यहाँ पर पुल्लिंग में एकम नहीं होगा, पुल्लिंग में क्या होगा? एकः बालकः, 2 बालको, 3 बालकाः, 4 बालकाः। पुनश्च एका बालिका, 2 महिले, 3 पेटिकाः, 4 पत्रिकाः। एकं पुस्तकं, 2 पुस्तके, 3 एकं पुस्तकम् अस्ति, 2 फले, 3 चित्राणि, 4 गृहाणि। एवं प्रकारेण अस्ति। भवन्तः पठन्ति वा? एकवारं पठन्तु।
एकः एकः बालकः बालकः द्वौ पुरुषः बालकाः दो त्रयः मार्गः एकः पुरुषः बालिका अस्ति द्वे महिला अस्ति चत्वारि द्वे फले त्रीणि चित्राणि चत्वारि गृहाणि एकं पुस्तकं द्वे फले त्रीणि चत्वारि गृहाणि चत्वारि गृहाणि स्पष्टमस्ति वा? महोदय हा? कुर्मः। अर्थात् पुल्लिङ्गे एकतः चत्वारि पर्यन्तं किं भवति? एकः द्वौ त्रयः चत्वारः। वदन्तु एकः द्वौ त्रयः चत्वारः। वदन्तु चत्वारः। किसी ने द्वयः बोला, द्वयः नहीं है। द्वयः कहाँ है? इधर द्वयः नहीं है। देखो एक में एकः द्वौ त्रयः चत्वारः। बोलो एकः द्वौ स्त्रीलिंगे एका द्वे तिस्रः चतस्रः। अत्र एकं द्वे त्रीणि चत्वारि नपुंसके। द्वे त्रीणि चत्वारि। स्पष्टं? स्पष्ट है ना? अच्छा, अत्र लघु लघु वाक्यानि सन्ति, भवन्तः पठन्तु। अत्र पठन्तु। कः अस्ति? विद्यालयः अस्ति। वदन्तु। विद्यालयः अस्ति। कः अस्ति? मयूरः अस्ति। मयूरः अस्ति। गाधर्वः वृक्षः अस्ति। कः अस्ति? मार्गः कः अस्ति? मार्गः कः अस्ति? स्यूतः अस्ति। बालकः किं बालकः करोति? बालकः क्रीडति। असः किं करोति? असः धावति। अशोः किं करोति? अशोः धावति। गजः किं करोति? गजः चलति। व्याघ्रः किं करोति? व्याघ्रः गर्जनं गच्छति। किं करोति? हरिणः हरिणः धावति। सुगः किं करोति? सुगः खादति। काकः किं करोति? काकः किं करोति? क्रीडति। बालकः किं करोति? बालकः किं करोति? बालकः रुदिति। पुरुषः वदति। पुष्पं किम् अस्ति? पुष्पम् अस्ति। किम् अस्ति? पुस्तकम् अस्ति। किम् अस्ति? मन्दिरम् अस्ति। किम् अस्ति? मानचित्रम् अस्ति। का अस्ति? द्विचक्रिका अस्ति। बालिका किं करोति? बालिका पठति। किं क्रीडति? महिला
अस्ति महिला किं करी का मोहिनी असी लिखति आरसी लेखनी अस्ति युवती युवती करोति युवती किं करोति नृत्यति किं करोति युवती पश्यति नर्तकी नर्तकी नृत्यति युवती किं करोति युवती पश्यति गायत्री किं करोति पुत्री गायति स्त्री पुत्री गायति पुत्रः करोति गायते मयूर का अस्ति मयूरः अस्ति हाँ, सुन्दरं धन्यवादः। अधुना सर्वे एकमेकं लघु लघु वाक्यं वदन्तु। हा, लघु लघु वाक्यं वदन्तु। बहूनि वाक्यानि पठितवन्तः, लघु लघु वाक्यम् एकमेकं वदन्तु। हा, विजयलक्ष्मी वदतु। तुलसी वदतु। आं महोदय। गजः किं करोति गजः चलति। सुमित्रा वदतु। अश्वः किं करोति अश्वः धावति रश्मिता। बालकः किं करोति बालकः हसति सुस्मिता। छात्रः किं करोति छात्रः पठन्ति पठति पठति छात्रः पठति हाँ। सागरिका। कः अस्ति पुस्तकम् अस्ति। कः अस्ति किम् उक्तवती उत्तरम् महोदय कः अस्ति वृक्षः अस्ति सुन्दरं। संगीता वदतु। कः अस्ति बालकः अस्ति संध्याराणी। भक्तः किं करोति भक्तः भजति। लोपामुद्रा। बालिका किं करोति बालिका पिबति दीपांजलि। रामः किं करोति रामः खादति दीपक। अस्तु शोभनम्। ममता वदतु। कः अस्ति मयूरः अस्ति हरप्रिया। बालकः किं करोति बालकः पठति। अर्पिता। बालिका किं करोति बालिका गायति सुनी। महोदय रामः खादति हेलो का वदति। एक्चुअली मेरा नेटवर्क प्रॉब्लम था तो मैंने अभी बोल पाया। अस्तु वदतु। व्याघ्रं किं करोति व्याघ्रं वर्णं खादति। अस्तु पुनश्च तृप्तिमयी वदतु। छात्रः किं करोति छात्रः गच्छति इप्सिता। गजः किं करोति गजः भ्रमति गायत्री। व्याघ्रः किं करोति व्याघ्रः गर्जति प्रलिप्ता। बालिका किं करोति बालिका क्रीडति। बालिका किं करोति बालिका क्रीडति। सुन्दरं। रश्मि। पुत्री किं करोति पुत्री गायति। रश्मिरेखा। अश्व किं करोति अश्व धावति। शुभलक्ष्मी। गोपालः किं करोति गोपालः खाद्यं खादति।
ज्योतिर्मयी मयूरः किं करोति मयूरः नृत्यति सुन्दरम् जन्मेजय वदतु। आं महोदय ब्राह्मणं किं करोति ब्राह्मणं पूजां करोति ब्राह्मणः ब्राह्मणः पूजां करोति इति सुन्दरं। गीता वदतु। रामं किं करोति राम पठति। अस्तु पुनश्च कः अस्ति गीता अभवत् न अनिमा वदतु। श्याम किं करोति श्याम खादति दमयन्ती आं महोदय बालकं लिखितवती बालकं लिखति बालकः लिखति बालकः लिखति पुष्पा बालकः किं करोति बालकः पठति पठति बोलो बालकः पठति बालकः पठति रेखा महोदय श्यामः वदतु। किं करोति श्यामः पुस्तकं पठति। दिव्यरञ्जना लक्ष्मणः किं करोति लक्ष्मणः खादति राजलक्ष्मी बालकः किं करोति बालकः खादति वनिता सीता किं करोति सीता नृत्यति अंकिता नायक बालिकाः किं करोति बालिकाः क्रीडति ज्योतिप्रभा बालिका किं करोति बालिका खादति। शुभलक्ष्मी नायक रामः किं करोति रामः भ्रमति। सुन्दरम्। एवं प्रकारेण केशाहो वदतु। रामः किं करोति रामः गायति। सुन्दरं धन्यवादः। अस्तु तो एवं प्रकारेण वयं पठितवन्तः अद्य एतावत् पर्यन्तमेव तिष्ठेत्। श्वः नूतनान् विषयान् आदाय आगच्छामः। इदानीं शान्तिपाठं कुर्मः समापयामः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यो नमो नमः। पुनर्मिलिष्यामः। शुभमस्तु शुभमङ्गलं शुभरात्रिः। ओम नमो नमः गुरुमा। नमो नमः।